नमस्कारः मित्राणि। अद्य नवरात्रस्य प्रथमदिनमस्ति। अद्य शैलपुत्री नामकदेवीं पूजयन्ति। शैलपुत्री इत्युक्ते पर्वतराजहिमवन्तस्य पुत्री। शैलपुत्री देवी वृषभारूढा अस्ति। देव्याः दक्षिणहस्ते त्रिशूलमस्ति, वामहस्ते कमलपुष्पमस्ति। अद्यतनवर्णः पीतवर्णः। अतः अद्य भक्तजनाः पीतवर्णस्य वस्त्रं धृत्वा पीतवर्णस्य पुष्पाणि उपयुज्य शैलपुत्रीदेवीं पूजयन्ति। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। सर्वेषां कृते नवरात्रस्य शुभाशयाः। नमस्कारः। पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।